पंचमोऽध्यायः चतुर्थः पादः। पंचमोऽध्यायः चतुर्थः पादः। पंचमोऽध्यायः चतुर्थः पादः। पादशतस्य संख्यादेर्वीप्सायां मुल्लोपश्च। पादशतस्य संख्यादेर्वीप्सायां मुल्लोपश्च। पादशतस्य संख्यादेर्वीप्सायां मुल्लोपश्च। दण्डव्यवसर्गयोश्च। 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 स्थूलादिभ्यः प्रकारवचनेकन्। स्थूलादिभ्यः प्रकारवचनेकन्। स्थूलादिभ्यः प्रकारवचनेकन्। अनत्यन्तगतोक्तात्। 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 न साम्यवचने। न साम्यवचने। न साम्यवचने। बृहत्या आच्छादने। बृहत्या आच्छादने। बृहत्या आच्छादने। अषडक्षाशितं बलं कर्मालं पुरुषाद्युत्तरपदात्खः। अषडक्षाशितं बलं कर्मालं पुरुषाद्युत्तरपदात्खः। अषडक्षाशितं बलं कर्मालं पुरुषाद्युत्तरपदात्खः। विभाषाञ्चेरधिक स्त्रियां। विभाषाञ्चेरधिक स्त्रियां। विभाषाञ्चेरधिक स्त्रियां। जात्यन्ताच्छबन्धुनि। जात्यन्ताच्छबन्धने। जात्यन्ताच्छबन्धने। स्थानान्ताद् विभाषासस्थानेनेति चेत्। स्थानान्ताद् विभाषासस्थानेनेति चेत्। स्थानान्ताद् विभाषासस्थानेनेति चेत्। किमेत्तिङ्गव्ययघातां किमेत्तिङ्गव्ययघातामद्रव्यप्रकर्षे। किमेत्तिङ्गव्ययघातामद्रव्यप्रकर्षे। अमुचच्छन्दसि। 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 अनुगादिनष्ठक्। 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 न च स्त्रियामै। न च स्त्रियामै। न च स्त्रियामै। अनिनुनः। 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 विसारिणो मत्स्ये। विसारिणो मत्स्ये। विसारिणो मत्स्ये। संख्यायाः क्रियाभ्याः वृत्तिगणने कृत्वसुच्। संख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसुच्। संख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसुच्। द्वित्रिचतुर्भ्यः सुच्। द्वित्रिचतुर्भ्यः सुच्। द्वित्रिचतुर्भ्यः सुच्। एकस्य सकृच्च। एकस्य सकृच्च। एकस्य सकृच्च। विभाषा बहुर्धा विप्रकृष्टकाले। विभाषा बहुर्धा विप्रकृष्टकाले। विभाषा बहुर्धा विप्रकृष्टकाले। तत्प्रकृतवचने मयट्। तत्प्रकृतवचने मयट्। तत्प्रकृतवचने मयट्। समूहवच्च बहुषु। समूहवच्च बहुषु। समूहवच्च बहुषु। अनन्तावसथेति अभेषजाञ्यः। अनन्तावसथेति भेषजाञ्यः। अनन्तावसथेति भेषजाञ्यः। देवतान्तात्तादर्थ्येयत्। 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 पादार्घाभ्यां च। पादार्घाभ्यां च। पादार्घाभ्यां च। अतिथेर्यः। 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 देवात्तल्। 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 अवेहिकः। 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 यावादिभ्यकन्। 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 लोहितान्मनौ। लोहितान्मणौ। लोहितान्मणौ। वर्णे चानित्ये। वर्णे चानित्ये। वर्णे चानित्ये। रक्ते। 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 कालाच्च। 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 विनयादिभ्यष्ठक्। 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 वाचो व्याहृतार्थायां। वाचो व्याहृतार्थायां। वाचो व्याहृतार्थायां। तद्युक्तात् कर्मणोन्। तद्युक्तात् कर्मणान्। तद्युक्तात् कर्मणान्। ओषधेरजातौ। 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 प्रज्ञादिभ्यश्च। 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 हृदस्तिकन्। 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 सस्नो प्रशंसायां। सस्नो प्रशंसायां। सस्नो प्रशंसायां। ऋकज्येष्ठाभ्यां तिलतातिलौ च छन्दसि। बृकज्येष्ठाभ्यां तिलतातिलौ च छन्दसि। बृकज्येष्ठाभ्यां तिलतातिलौ च छन्दसि। बह्वल्पार्थाच्छस्कारकादन्यतरस्यां। बहुवल्पार्थाच्छस्कारकादन्यतरस्यां। बहुवल्पार्थाच्छस्कारकादन्यतरस्यां। संख्यैकवचनाच्च वीप्सायां। संख्यैकवचनाच्च वीप्सायां। संख्यैकवचनाच्च वीप्सायां। प्रतियोगे पञ्चम्यास्तसिः। प्रतियोगे पञ्चम्यास्ततिः। प्रतियोगे पञ्चम्यास्तसिः। अपादाने च हीयरुहोः। अपादाने च हीयरुहोः। अपादाने च हीयरुहोः। अतिग्रहाव्यथनक्षेपेष्वकर्तरि तृतीयायाः। अतिग्रहाव्यथनक्षेपेष्वकर्तरि तृतीयायाः। अतिग्रहाव्यथनक्षेपेष्वकर्तरि तृतीयायाः। हीयमानपापयोगाच्च। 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 षष्ट्याव्याश्रये। षष्ठ्याव्याश्रये। षष्ठ्याव्याश्रये। रोगाच्चापनयने। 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 कृभ्वस्तियोगे सम्पद्यकर्तरिच्विः। कृभ्वस्तियोगे सम्पद्यकर्तरिच्विः। कृभ्वस्तियोगे सम्पद्यकर्तरिच्विः। अरुर्मनुश्चक्षुश्चेतो रहो रजसां लोपश्च। अरुर्मनश्चक्षुश्चेतो रहो रजसां लोपश्च। अरुर्मनश्चक्षुश्चेतो रहो रजसां लोपश्च। विभाषा सातिकार्त्स्न्ये। विभाषा सातिकार्त्स्न्ये। विभाषा सातिकार्त्स्न्ये। अभिविधौ सम्पदा च। अभिविधो सम्पदा च। अभिविधो सम्पदा च। तदधीनवचने। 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 देयेत्रा च। देयेत्रा च। देयेत्रा च। देवमनुष्यपुरुषपुरमर्त्येभ्यो द्वितीया सप्तम्योर्बहुलम्। देवमनुष्यपुरुषपुरमर्तेभ्यो द्वितीया सप्तम्योर्बहुलम्। देवमनुष्यपुरुषपुरुमर्तेभ्यो द्वितीया सप्तम्योर्बहुलम्। अव्यक्तानुकरणाद्व्यजवराद्धादनितौडाच्। अव्यक्तानुकरणाद्व्यजवरार्थादनितौडाच्। अव्यक्तानुकरणाद्व्यजवरार्थादनितौडाच्। क्रियो द्वितीय तृतीय शम्बबीजात् कृशौ। क्रियो द्वितीय तृतीय शम्बबीजात् कृशौ। क्रियो द्वितीय
तृतीये शुम्भबीजात् कृशौ संख्यायाश्च गुणान्तायाः संख्यायाश्च गुणान्तायाः संख्यायाश्च गुणान्तायाः समयाच्च यापनायां समयाच्च यापनायां सपत्रनिष्पत्रादतिव्यथने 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 निष्कुलान्निष्कोषणे निष्कुलान्निष्कोषणे सुखप्रियादानुलोम्ये सुखप्रियादानुलोम्ये दुःखात् प्रातिलोम्ये दुःखात् प्रातिलोम्ये शूलात् पाके शूलात्पाके सत्यादशपथे सत्यादशपथे मद्रात् परिवापणे मद्रात् परिवापणे समासान्ताः समासान्ताः न पूजनात् न पूजनात् किमः क्षेपे किमः क्षेपे नयस्तत्पुरुषात् नयस्तत्पुरुषात् पथो विभाषा पथो विभाषा बहुव्रीहो संख्यये डजबहुगणात् बहुव्रीहो संख्यये डजबहुगणात् ऋक्पूरब्धूः पथामानक्षे ऋक्पूरब्धूः पथामानक्षे अच् प्रत्यन्व पूर्वात् सामलोम्नः अच् प्रत्यन्वः पूर्वात् सामलोम्नः अक्ष्णो दर्शनात् दर्शनात् अचतुरविचतुरसुचतुरस्त्रीपुंसधीन्वनडुहर्कसाम वाङ्मनसाक्षि भ्रुवदार गवोर्वष्ठीव पदष्ठि वनक्तं दिवरात्रिं दिवाहर्दिवस रजस निःश्रेयश पुरुषायुषद्वायुषत्रयायुषर्ग्यजुष जातोक्षमहोक्ष वृद्धोक्षोपशुनगोष्ठश्वाः अचतुरविचतुरस्त्रीपुंसधीन्वनडुहर्कसाम वाङ्मनसाक्षि भ्रुवदार गवोर्वष्ठीव पदष्ठि वनक्तं दिवरात्रिं दिवाहर्दिवस रजस निःश्रेयस पुरुषायुषद्वायुषत्रयायुषर्ग्यजुष जातोक्षमहोक्ष वृद्धोक्षोपशुनगोष्ठश्वाः अचतुरविचतुरसुचतुरस्त्रीपुंसधीन्वनडुहर्कसाम वाङ्मनसाक्षि भ्रुवदार गवोर्वष्ठीव पदष्ठि वनक्तं दिवरात्रिं दिवाहर्दिवस रजस निःश्रेयस पुरुषायुषद्वायुषत्रयायुषर्ग्यजुष जातोक्षमहोक्ष वृद्धोक्षोपशुनगोष्ठश्वाः ब्रह्महस्तिभ्यां वर्चसः अवसमन्देभ्यस्तमसः श्वसोऽवसीयः श्रेयसः अन्वोतप्ताद्रहसः प्रतेरुरसा सप्तमी स्थात् अनुगवमायामे द्विस्तावा त्रिस्तावा वेदिः उपसर्गादध्वनः तत्पुरुषस्याङ्गुलेः संख्याव्ययादेः अहः सर्वैकदेशसङ्ख्यातपुण्याच्च रात्रेः अह्नो न एतेभ्यः न संख्यादेः समाहारे उत्तमैकाभ्यां च राजाः सखिभ्यश्च गोरतद्धितलुके अग्राख्यायामुरसः अनोष्माया सरसां जातिसंज्ञयोः ग्रामकोटाभ्यां च तक्ष्णः अतेः शुनः उपमानादप्राणिषु उत्तरमृगपूर्वाच्च सक्थनः नावोद्विगोः अर्धाच्च खार्याः प्राचां द्वित्रिभ्यामञ्जलेः अनसन्तान्नपुंसकाच्छन्दसि ब्रह्मणो जानपदाख्यायां कुमहद्भ्यामन्यतरस्यां द्वन्द्वाच्युतशहान्तात् समाहारे अव्ययी भावे शरत्प्रभृतिभ्यः अनश्च नपुंसकादन्यतरस्यां नदीपौर्णमास्याग्रहायणेभ्यः झयः गिरेश्च सेनकस्य बहुव्रीहो सख्यक्ष्णोः स्वाङ्गात्षत् अङ्गुलेर्दारुणी द्वित्रिभ्यां शमूर्ध्नः अपूरणी प्रमाण्योः
धरणी प्रमाण्योः अन्तर्बहिर्भ्यां च लोम्नः अन्तर्बहिर्भ्यां च लोम्नः अन्तर्बहिर्भ्यां च लोम्नः ऐनासिकायाः संज्ञायां न संचास्थूलात् ऐनासिकायाः संज्ञायां न संचास्थूलात् ऐनासिकायाः संज्ञायां न संचास्थूलात् उपसर्गाच्च उपसर्गाच्च सुप्रातसुश्वसु दिवशारिकुक्षचतुरश्रेणीपदाजपदपृष्ठपदाः सुप्रातसुश्वसुदिवशारिकुक्षचतुरश्रेणीपदाजपदपृष्ठपदाः सुप्रातसुश्वसुदिवशारिकुक्षचतुरश्रेणीपदाजपदपृष्ठपदाः नैदुः सुभ्यो हलिसख्योरन्यतरस्यां नैदुः सुभ्यो हलिसख्योरन्यतरस्यां नैदुः सुभ्यो हलिसख्योरन्यतरस्यां नित्यमसिच् प्रजामेधयोः नित्यमसिच् प्रजामेधयोः नित्यमसिच् प्रजामेधयोः बहुप्रजाश्छन्दसि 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 धर्मादनिच् केवलात् धर्मादनिच् केवलात् धर्मादनिच् केवलात् जम्भासु हरिततृणसोमेभ्यः जम्भासु हरिततृणसोमेभ्यः जम्भासु हरिततृणसोमेभ्यः दक्षिणेर्मालुब्धयोगे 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 इच् कर्मव्यतिहारे इच् कर्मव्यतिहारे इच् कर्मव्यतिहारे द्विदण्ड्यादिभ्यश्च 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 प्रसंभ्यां जाननोर्जुः प्रसंभ्यां जाननोर्जुः प्रसंभ्यां जाननोर्जुः ऊर्ध्वाद्विभाषा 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 ऊधसोनं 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 धनुषश्च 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 वासञ्ज्ञायां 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 जायायानिं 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 गन्धस्येदुत्पूतिसुसुरभिभ्यः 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 अल्पाख्यायाम् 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 उपमानाच्च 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 पादस्य लोपो हस्त्यादिभ्यः पादस्य लोपहस्त्यादिभ्यः पादस्य लोपहस्त्यादिभ्यः कुम्भपदीषु च कुम्भपदेषु च कुम्भपदेषु च संख्यासु पूर्वस्य संख्यासु पूर्वस्य वयसि दन्तस्य दत्रे वयसि दन्तस्य दत्रि वयसि दन्तस्य दत्रे छन्दसि च छन्दसि च स्त्रियां संज्ञायां स्त्रियां संज्ञायां विभाषाश्यावारोकाभ्यां विभाषाश्यावारोकाभ्याम् अग्रान्तशुद्धशुभ्रवृषवराहेभ्यश्च अग्रान्तशुद्धशुभ्रवृषवराहेभ्यश्च ककुदस्यावस्थायां लोपः लोपः त्रिककुत्पर्वते त्रिककुत्पर्वते उद्विभ्यां काकुदस्य उद्विभ्यां काकुदस्य पूर्णाद्विभाषा पूर्णाद्विभाषा सुहृद्दुर्हृदो मित्रामित्रयोः सुहृद्दुर्हृदो मित्रामित्रयोः पुरः प्रभृतिभ्यः कप् इनः स्त्रियां नद्यऋतश्च नद्रीतश्च शेषाद्विभाषा न संज्ञायां ईयसश्च वन्दिते भ्रातुः ऋतश्छन्दसि नाडीतन्त्र्योः स्वाङ्गे नाडीतन्त्र्योः स्वाङ्गे निष्प्रमाणिश्च निष्प्रमाणिश्च